ॐ ॐ ओङ्काररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्धूरमूर्तिम् योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डम् क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वानिशि।